तत् परमेश्वरधर्मः तदुपासनस्यैव मोक्षसाधनस्य हिततमत्वात्। अत्र तमपा हिततमः तत्र धर्मार्थकाममोक्षान् व्यावृत्त्येषु तरपा निर्वाह और तम भवति हिततमः मोक्षः। मोक्षसाधनस्य हिततमत्वात् मध्ये च एष एव साधु कर्म कारयति यम यमेभ्यः लोकेभ्यः उन्निनीशते एष एव साधु कर्म कारयति तम यमधो निनीशते। ये भारत गायत्री स्मर्यते भवता शिवम मणि त्रिपाठी जी। भारत गायत्र्यां वर्तते एकस्सु वर्तते धर्मं न धर्मं जघ्यात् जीवितस्यापि हेतु। द्वितीयं वर्तते जानामि धर्मं न च मे प्रवृत्ति जानाम्य धर्मं न च मे निवृत्तिः केनापि देवेन हृदय स्थितेन यथा निक्तोऽसु तथा करोमि। तो यम त्वं मनुष्याय हिरतमः तत्र यत् एष हि एव साधु कर्म कारयति केनापि देवेन हृदय स्थितेन यथा निरुक्तोऽसु तथा करोमि। यम उन्निनीशते लोकेभ्यः एभ्यः लोकेभ्यः उपरितनेभ्यः लोकेभ्यः लोकेषु प्रापयितुं लोकेषु लोकान् प्रापयितुम् इच्छति स तेभ्यः साधु कर्म कारयति। येषु हि एव असाधु कर्म कारयति तम यमधो निनीशते। तो यमहस्तनेषु लोकेषु यम निपातयितुम् इच्छति तेभ्यः असाधु कर्म कारयति। सर्वकर्म कारयितृत्वम् अस्य श्रूयते। तथा तद यथा रथस्यारेषु नेमिरर्पिता नाभौवरार्पिताः एवमेवेता भूतमात्राः मात्रासु अर्पिताः। प्रज्ञामात्रा प्राणे अर्पिता इति जड़चेतनात्मक सकल प्रपंचाधारत्वं श्रूयते। तच्च परमेश्वर धर्मः न तो जीव धर्मः न तो प्रज्ञात जीव भाव ईश्वर इंद्र प्रज्ञात जीव भाव इंद्रादीनां धर्मः। स्पष्टं भवति क्यों जी बॉबी भट्ट जी साहब। अतः परमेश्वर धर्मं माहु धर्मं धर्मं कल्पादि इह उपास्यते इन्द्रो लभते। परमेश्वर धर्मानाहु परमेश्वर धर्मत्वात् तत्र बाहुल्यात् परमेश्वर इदानीं परमेश्वर धर्म किम् इंद्रे न सन्ति इंद्रे भी सन्ति। तो इंद्र समानाधिकरण्येन अमिन्द्रः अमृतो अजरमृतम् अभुवम् इत्यादि इंद्र धर्मे इंद्रस्य भी परमेश्वरं धर्मः वर्तते। किन्तु बाहुल्यात् इहोपास्य इंद्रो न भवति। तत्र परमेश्वर धर्माणां बाहुल्यम् अत्र न भवति। तत्र अहम् इन्द्रः त्वार्ष्टं महनम् इत्यादि तत्तु परमेश्वर कार्यं परमेश्वर धर्माः न सन्ति। तदैव परमेश्वर धर्माणां बाहुल्यात् अत्र उपास्यत्वम् इन्द्रस्य न भवति किन्तु परमेश्वरस्य एव। कथम् इन्द्रो जीवत्वाद् अनुपास्योऽपि स्वविषयम् उपासनम् उपदिशति इति आशङ्क्यम् आह। तो तर्हि इन्द्रेण किं प्रोक्तम् अहमाम् उपास्व। इन्द्रेण कथम् इन्द्रो जीवत्वादनुपास्य नाम जीवश्च सर्वजीवेषु तत् हिरण्यगर्भपर्यन्तानाम् एव वेदान्ति मते एकजीववाद प्रक्रियायाम् एकः जीवः हिरण्यगर्भ एव वर्तते। अन्ये सर्वे चिदाभासाः यद्वा किं भवन्ति जीवाभासाः एव। तो येषां जीवेषु अन्यचित् कस्यचित् उपासना किं सिद्ध्यति। यः स्वतः कर्तृत्व भोक्तृत्व सुखित्व दुःखित्व संसारित्व सामान्यात् अन्योन्यस्य उपासनया किं प्रयोजनम्। एवम् इन्द्रस्यापि जीवत्वात् अनुपास्यत्वम् अस्ति एव तावत् स्वविषयम् उपासनाम् उपदिशति। तो इन्द्रः कथयति अहम् इन्द्रः अहं प्राणोऽस्मि प्राज्ञात्मा अजरममृतम् अभयं माम् उपास्व। तो तत्र इन्द्रः अहम् इति इन्द्रपदेन शतक्रतुः विडौजा पाकशासनः तुराषाढ् इत्यादि पदवाच्यः इन्द्रः स्वात्मनः उत्वास्यत्वं न ज्ञापयति। किन्तु समानाधिकरण्येन यदा पुरा हिरण्यगर्भे अन्तस्तद्धर्मोपदेशात् इत्यस्मिन् सूर्यमण्डलान्तर्वर्ती हिरण्यगर्भस्य अपि परमेश्वरत्वं कथम् अभेदात् परमेश्वराभेदात् कुलालादीनामपि
यथा घटस्य कर्तृत्वं कुलालादीनां न भवति। कः शिरश्चालन शिरपृष्ठ कटिचालनम् और दण्डादि तत्र दण्डादिप्रयोगेन चक्रचालनं तत् केवलं प्रतिभोहदमरण्यत्वादिवत् कुलालानां तत्र कर्तृत्वं भवति। कर्तृत्वम् आपाततः सर्वकर्तुः परमेश्वरस्य एव भवति। तो कथम इंद्रो जीवत्वादनुपास्योपि स्वविषयम् उपासनम् उपदिशति इति आशंक्यामाह शास्त्र दृष्ट्या तूपदेशो वामदेववत्। शास्त्र इत्यादि शास्त्र दृष्ट्या शास्त्रम किम अनेन जीवेनात्मना अनुप्रविश्य नाम रूपे व्याकरवाणी। ये शास्त्र दृष्ट्या ये अत्र उपदेशः वर्तते। उपदेशः इंद्रादीनां यत् उपास्यत्वं भवति तत् शास्त्र दृष्ट्या वामदेवादिवत्। वामदेवादिव गर्भ एव सन् वामदेवः उवाच आम् मनुरभवन्नहं सूर्यः। तत्र वामदेवः वामदेव इति पदवाच्यः कश्चित् व्यक्तिविशेषः आत्मानम् अहं मनुरभवम् अहं सूर्यः इत्यादिवत् स्वात्मानं न ज्ञापयति, किन्तु आत्मदृष्ट्या तत्र शास्त्रदृष्ट्या तु उपदेशः तत्र केवलं परमेश्वर एव वामदेवादि परमेश्वरेण तादात्म्यापन्नः परमेश्वरम् आत्मदृष्ट्या ज्ञात्वा वामदेवः एवम् उक्तवान् अहं मनुरभवं सूर्यश्च इति उपदिदेश। नो चेत् यदि कश्चित् चैत्रः मैत्रवा एवं ब्रूयात् अहमपि सूर्यः अहं मनुः आसं सूर्यः आसं तस्य तु उन्मत्तप्रलापः भविष्यति। अनेन जीवेनात्मनानुप्रविश्य नामरूपी व्याकरवाणी इत्यादि शास्त्र दृष्ट्या सर्वशब्दवाच्यत्वात् परमेश्वरस्य स्वशरीरकतया स्वशब्दवाच्यं परमेश्वरम् एव उपास्यत्वेन उपदिष्टवान् इन्द्रः। तो परमेश्वरस्य स्वशरीरकतया अत्र स्वशरीरकतया इति अत्र किञ्चित् आगमशास्त्र ये अहं प्रतीतिरप्येषा किं वर्तते त्रिपाठी जी अहं प्रतीतिरप्येषा शरीराद्यवसायिनी। जी स्वामिचरण। अहं प्रतीतिरप्येषा शरीराद्यवसायी शरीरपर्यन्तं तत्र शरीरेषु अपि चैत्यमानेषु पृथिव्याहृदयेऽपि वर्तते। देहादिषु चैत्यमानेषु चिदात्मैक्यप्रतिपत्तिदार्ढ्यं जीवन्मुक्ति। तत्र इन्द्रः स्वशरीरे इन्द्र शतक्रतुः शताक्ष इत्यादि यः इन्द्रस्य शरीरं विग्रहं तस्मिन् तस्यापि परमात्मना परमेश्वरेण अधितिष्ठतत्वात् परमेश्वरेण तत्र परमेश्वरस्य तत्र व्याप्त्या चिदात्मैक्यप्रतिपत्त्या चिदात्मैक्यप्रतिपत्तिदार्ढ्याः परमेश्वरस्य स्वशरीरकतया स्वशब्दवाच्यं परमेश्वरम् एव उपास्यत्वेन उपदिष्टवान् इन्द्रः, न तु इन्द्र कश्चित् देवताविशेषः। विरूपाक्ष पंचाशिकायां कथयति देवेषु अधिकारमलम् अपोह्य शिववदपश्यदात्मानम्। भगवता विरूपाक्षेन यदानीम् इन्द्रः पुरा तु इन्द्र एव देवतानां सम्राट् इति नामधेयः, किन्तु यदानीम् आत्मनः शिवत्वं प्रत्यभिज्ञातम् इन्द्रेण भगवतः विरूपाक्षस्य उपदेशेन तदानीं स आत्मनः शिवत्वं यदि जः स्वात् आत्मनः शिवत्वं जानाति तस्य इन्द्रस्य पदव्याः इन्द्रस्य ऐश्वर्ये तस्य कियत् अनुरागः स्यात् स ततः निर्विण्णः एव। देवेषु अधिकारमलम् अपोह्य अधिकारमलम् अपि उत्सृष्टवान्। अहम् इन्द्रः देवतानां राजा अमरावत्याः सम्राट् अहमस्मि इति अहङ्कारं परित्यक्तवान्। शिववत् तपश्यदात्मा एवं स एव इन्द्रः अत्र अभिप्रेतः। स एव इन्द्रः अहमिन्द्रः प्राणात्मा इति यः इन्द्रः आत्मनः उपास्यत्वं ज्ञापितवान् तस्य इन्द्र इति देवताविशेषस्य उपास्यत्वे तत्र प्रयोजनं नास्ति अस्य शास्त्रवाक्यस्य, किन्तु स्वशब्दवाच्यं परमेश्वरम् एव उपास्यत्वेन उपदिष्टवान् इन्द्रः। अतः इन्द्रशब्देन उपदेशः कस्य परमेश्वरस्य न तु कस्य देवताविशेष। अत्र पुरा जीवभावः तत्र किं प्रतिज्ञात जीवभावस्य इन्द्रस्य उपास्यत्वम् अत्र व्यावर्तितम्। तत्र दृष्टान्तः शास्त्रदृष्ट्या तूपदेशः वामदेववत्। तो दृष्टान्तं
दृष्टान्तम् आह वामदेववत् वामदेवो हि स्वस्य परमेश्वरात्मवत् आत्मत्वदृष्ट्या अहं मनुरभवम् अहं सूर्यश्च इति उपदिदेश गर्भ एव सन् यथा पुरा इमे गर्भ यथा अस्य अष्टावक्रस्य विषये प्रसिद्धं महाभारतादौ अष्टावक्रः स्वपितरम् अध्यापयन् अष्टावक्रस्य पिता कः आसीत् उद्दालकः अरुणिवार तो तम अध्यापयन् भगवन् कहोल कहोलः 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 स्वपितरम् अशुद्धं पाठयन् श्रुत्वा मातुः गर्भे एव पितरं निवारयति स्म तस्य पिता सामवेदम् अध्यापयन् नासीत् तो क्वचित् स्वरादीनां भ्रंशे सति तेन गर्भ एव प्रोक्तं भोः पितृचरणा भवता शुद्धम् अध्याप्यत् एवं इहापि वामदेवः गर्भ एव सन् वामदेवः उवाच अहं मनुरभवम् अहं सूर्यश्च इति उपदिदेश तद्वदिन्द्रोपदेशः तत्र वामदेवः गर्भे डिम्बाकृतिः वामदेवः अहं मनुरभवम् अहं सूर्यः इति वक्तुं न शक्नोति तस्य विसङ्गतिः स्यात् वचने किन्तु परमेश्वरात्मदृष्ट्या गर्भ एव अग्रे वक्ष्यति शुकादीनां मोक्षश्रवणस्तु अर्थवादमात्रम् मोक्षश्रवणम् अर्थवादमात्रम् ये शुकाः वामदेवः सर्वे गुरुसदनादिपूर्वकं गुरोः सकाशात् अध्यात्मविद्याम् आत्मज्ञानं प्राप्तवन्तः तत् विद्यायाः स्तुत्यर्थम् एवं वर्तते ते जात एव सर्वे ब्रह्मज्ञाः आत्मज्ञाः अभवन् अहं मनुरभवम् इति उपदेशः परमेश्वरात्मत्वदृष्ट्या परमेश्वरेण ऐक्यं प्राप्ताः यद्वा परमेश्वरस्य ऐक्यं जानानः गर्भ एव स्थिताः वामदेवादयः ते अहं मनुरभवम् अहं सूर्यश्चिति वदति सहजं ज्ञानम् एतेषाम् आसीत् परमेश्वरात्मैक्यज्ञानम् येषां सहजम् तो अब मोक्षश्रवणं यतो हि सर्वो जनाः केचन गुरुपसदनं विना शास्त्राणि अनधीत्य अपि शास्त्रस्य महातात्पर्ये अनिष्ठिताः सन्तः अपि कदाचित् स्वात्मानं महो परमेश्वर इति घोषयन् उपहास्यास्पदाः न भवेयुः इति कृत्वा गर्भये तैः अपि गुरुपसदनं गुरोः शुश्रूषा वेदान्तश्रवणं सर्वं यथावत् विहितम् किन्तु शास्त्रदृष्ट्या तु परमेश्वरात्मैक्यं प्राप्ताः निसर्गतः एव जात एव ते परमेश्वरेण ऐक्यं आत्मनः ज्ञातवन्तः अत एव अहं मनुरभवम् अहं सूर्यश्च इति उपदिदेश तदव इन्द्रोपदेश इहापि इन्द्रोऽस्मि प्राणोऽस्मि प्राज्ञात्मा इन्द्रोऽस्मि प्राणात्मा प्राज्ञः अजरम् अमृतं मामुपास्व अत्र इन्द्रः स्वयं आत्मनः उपास्यत्वं न प्रतिपादयति न ज्ञापयति किन्तु येन परमेश्वरेण इन्द्रः ऐक्यं प्राप्तः तस्य उपास्तौ अस्य वाक्यस्य प्रयोजनं वर्तते कथं भगवन् मिश्रमभाग आज्ञा स्वांकाला अथवा वेदांत विज्ञानोपलब्धया लब्धया ब्रह्मात्म सामरस्य भावनया ब्रह्मभावमुपगतस्य विगलित मनुष्यादिदेह विषय कल्पित अहं भाव संकोचस्य संपन्न विश्वाकार पराहं भावस्य वामदेवस्य स्वात्मनः सर्वगतत्वावगमान् मनुसूर्यादि प्रपंच भावोक्तिः अतः अर्थांतर ऊहे तदवेन्द्रोपदेश अत्र शास्त्रदृष्ट्या तु उपदेशः वामदेववत् अत्र केवलं दृष्टान्तमात्रं दीयते और अस्य दृष्टान्ते किमपि अर्थान्तर ऊहा अत्र वर्तते वेदांत विज्ञान उपलब्धया वेदांत विज्ञानस्य सहजम् एव ज्ञानं वामदेवस्य आसीत् गर्भ एव सन् ब्रह्मात्म सामरस्य भावना तस्य ब्रह्मात्म सामरस्य और परमेश्वरात्म दृष्ट्या
परमेश्वरात्मदृष्टिः अस्मिन् किञ्चित् भेदः वर्तते। ये ब्रह्मात्मैक्य ब्रह्मात्मसामरस्य भावनायाः ब्रह्मभावम् उपगतस्य तत्र यद्यपि ब्रह्मभावम् उपगताः विगलितमनुष्यादिदेहविषयक तत्र अहं वामदेवः इत्यादि देहविषयक अहंभावः यस्य विगलितः अहंभावस्य संकोचे सति संपन्न विश्वाकार पराहं भावस्य वामदेवः विश्वाहंकार पराहंता भावं प्राप्त। अतएव एवं उक्तम् अहम् अहं सूर्यः अहं मनोरभमम् अहं सूर्यश्च। मनोरपि आत्मत्वात् सूर्यश्चापि आत्मत्वात् और आत्मनः तु देहात् तत्र आत्मनः सर्वात्मभाव संकोच हेतूनां अभावात् अहमेव तत्सर्वम् अभवम् इति वामदेवः प्रतिपेदे। संपन्न विश्वाच प्रपंच भाव एवं इंद्रस्यापि निश्चीयते। तो यथा वामदेव दृष्टान्ते अर्थदार्ष्टान्ते वामदेवः दृष्टान्तः इंद्रस्य। इंद्रः क्वासीत् इंद्रस्य दृष्टान्ते प्राणोऽस्मि प्राज्ञात्मा इति प्राणशब्देन परं ब्रह्म उच्यते। तस्य आनन्दरूपेत्वेन सकल प्राणहेतुत्वात् प्राण एव प्राज्ञात्मा आनन्दो अजरो अमृत इति श्रवणात्। तो इंद्रः प्राज्ञोऽस्मि प्राज्ञात्मा इति यत् इंद्रेण प्रोक्तं तत्र प्राणः अहम् इंद्रः प्राणोऽस्मि प्राज्ञात्मा इंद्रत्वादिकं व्यावृत्य यः ब्रह्मरूपः प्राणः अवशिष्यते तेन तादात्म्यापन्नः तस्यैव अहम् आत्मदृष्ट्या तमेव अधिगम्य प्राणशब्देन स एव परब्रह्म प्राज्ञात्मा आनंदो अजरो अमृतः इति श्रुत्या तम एव मां तादृशं माम् उपास्व इति अस्य वाक्यस्य सम्यक् अर्थः। तथा च अहं ब्रह्मास्मि माम् उपास्व इति ब्रह्मदृष्ट्योपदेशः। ब्रह्मणः तत्र उपास्यत्वं यद्यपि उपास्यत्वभावः ब्रह्मणे नास्ति तत्र उपास्यत्व स्वात्मा भेदेन उपास्य इत्येव अस्य उपासनाया अर्थः आत्मेत्युपासीत शान्ततज्जलानित्युपासीत यत्र क्वापि उपास्यत्वम् उपास्य ब्रह्मणः जिज्ञास्य ब्रह्मणो अभेदं विच्छन्ति आचार्याः। यापि उपास्य ब्रह्म तत्र यद्यपि उपास्य ब्रह्म एव जिज्ञास्य ब्रह्म नाम एभ्यः न स्वीक्रियते उपास्य ब्रह्म एव भवति। येषां मते यथा भवतीकार मते भवति श्रवणं मननं निदिध्यासनं तदनन्तरं साक्षात्कारः एवमेव एभ्यः अपि उपास्यत्वम् एव ब्रह्मणः स्वीक्रियते। तथा ही कृष्णादयो अपि अर्जुनादीन् प्रति उपदिष्टवन्तः। कृष्णस्य यद् कस्मिन् दशमे नवमे अथवा किं ज्ञातेन किमेतेन तवार्जुन विष्टभ्यामहं कृष्ण एकांशेन स्थितो जगत् वादः प्रवद यत् तस्मिन् सम्पूर्णं नवमेऽध्याये वर्तते। वादः प्रवदतामहं विभूति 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 जी। तो तत्र किञ्चित् केनचित् नास्तिकेन तत्र प्रत्याक्षिप्तं यत् भगवान् कृष्णः अहमविकाया सर्वं विश्वस्मिन् यत्किमपि श्रेष्ठजातं तत् अहमेव अस्मि इति तत्र ज्ञापितवान्। तत्र कृष्णस्य देवकी सूनो कृष्णस्य अत्र वासुदेवस्य वसुदेवसूनस्य कृष्णोः तत्तद्भावम् अत्र नाभिप्रेतम् किन्तु सर्वात्मभावस्य सर्वात्मत्वं सर्वात्मरूपस्य सर्वभूतान्तरात्मनः कृष्णस्य तत्तद्भावेन आत्मनः ज्ञापनम् अत्र अभिप्रेतम्। अत एव नात्र अहमहमिका इति दोषः प्रसज्यते। तत्र भगवतः कृष्णस्य किं वर्तते यद्यद् विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंश सम्भवम्। यद् विभूतिमत्त्वं यत् सत्त्वं यद्यद् ऊर्जितं स्फूर्जितं सत्त्वं तत्सर्वं मम तेजसा एव समुत्पन्नम्। अर्थात् मम तत्र ममकारः अत्र मम सर्वभूतान्तरात्मनः यद्वा ब्रह्मणः ब्रह्मरूपेण अहमेव एतेषां रूपेण विराजमानः इति भगवतः अभिप्रायः। तथा हि कृष्णादयोऽपि अर्जुनादीन् प्रति एवम् उपदिष्टवन्तः।
वृष्णीनां वासुदेवोऽस्मि अतएव पृथक्तया वृष्णीनां वासुदेवोऽस्मि इति उपस्थाप्यते। हाँ, ये अत्र वृष्णीनां वासुदेव नो चेत् सर्वे वृष्णीनां वा सर्वात्म भावम उद्दिश्य यदि एवं न प्रोक्तं स्यात् तो वृष्णीनां वासुदेवम् इति किमर्थम्? प्रत्यवताति। जस्य किञ्चित् श्रीवार्गमणिदीपिका अवलोक्यते अध्यात्मसम्बन्ध भूमा हि अस्मिन् आत्मोपदेशादिति हेतोः मामेव विजानीहि इति सावधारणवाक्येन त्रिशीर्षाणं द्वार्ष्टम् इत्यादिना स्वचरितोपन्यासेन इदानीं सर्वात्मभावं प्राप्तः परमेश्वरः तस्य द्वार्ष्ट्र इन्द्रस्य यदि नाम वर्तते निघण्टु इत्यादि वार्त्रघ्न गोत्रभिदं गोविदं वार्त्रघ्न वार्त्रं वार्त्रघ्नं वृत्रासुरं त्वाष्टं त्रिशीर्षाणं त्वाष्टम् अहनं तो तत्र अत्र किं भवति जीवत्व प्रज्ञातजीवत्व जीवत्व आत्मनः जीवभावम् अत्र आसाद्य एवं उक्तं नो चेत् त्वाष्टवृत्रादीनां निग्रह परमेश्वर भावेन न सिद्ध्यति इत्यादिना स्वचरितोपन्यासेन च आत्मना स्वात्मन एव उपास्यत्वेन उपदेशात् इत्यर्थमभिप्रेत व्याचष्टे तो इन्द्रः स्वयं मामेव उपास्व इति इन्द्रः प्रोक्तवान् न तु मम मम मां समानाधिकरण्येन मां परमेश्वरम् इति यत् प्रोक्तं तत्र इति अर्थम् अभिप्रेत्य व्याचष्टे नायम् इत्यादिना उपसंहारः इति एतत् हिततमत्व उपक्रमस्य उपलक्षणम् तत्र इन्द्रः इदानीं वरं ब्रूहि इत्युक्ते प्रतर्दनः वरं ब्रूहि इति उक्तं त्वमेव वरं ब्रूहि त्वमेव वरं ब्रूहि यत् मनुष्याणां हिततं तन्मे ब्रूहि मत्कृते ज्ञापयताम् तो मनुष्येषु मनुष्याणां हिततमः भवति मोक्षः सर्वानर्थनिवृत्ति परमानन्दरूप प्राप्तिरूप मोक्षः एव मनुष्याणां हिततमः भवति हिततमं मत्कृते ज्ञापय इति प्रतर्दने इन्द्राय ब्रूते उपसंहार इत्येतत् इति अच्छा मध्यगत त्वार्ष्टवधादिलिङ्गबाहुल्यं प्रबलम् इति भावः अत्र शंका भवति उपक्रमोपसंहार अपेक्षायाः अवधारणश्रुत्युपबृंहितम् अवधारणश्रुतिः अत्र उपक्रम उपसंहार इति अपेक्षया अवधारणश्रुतिः तत्र प्रबलतरा मन्यते कैश्चित् उपक्रमोपसारः उपक्रमः उपसंहारः भवति अहमिन्द्रः प्राज्ञोऽस्मि प्राणात्मा अहमिन्द्रः इति उपसंहारश्रुति अस्य एतत् श्रुतेः उपक्रमभाग उपसंहारः मामेव उपास्व अस्य अपेक्षया अवधारणश्रुतिः यद्वर्तते प्राज्ञोऽस्मि प्राणात्मा अजरम् अमृतम् इत्यादि एतेषाम् अवधारणश्रुतीनां भवति मध्यगतत्वात् त्वार्ष्टवधादिलिङ्गबाहुल्यम् अत्र त्वाष्टवधादिलिङ्गेभ्यः इन्द्रस्य यत् अनुमानं भवति तस्य मध्यगत सावधारणश्रुतेः श्रुत्या यत् त्वाष्टवधादिलिङ्गबाहुल्यात् यत् इन्द्रत्वं साध्यते तस्य बाहुल्यं तस्यैव प्राबल्यम् इति भावः तत्र उपक्रमादिति यत्तथा च परमेश्वरधर्माणाम् एव भूयस्त्वात् इन्द्रलिङ्गानां भूयस्त्वसिद्धम् तो अत्र एक भूयस्त्वं परमेश्वरधर्माणां भूयस्त्वम् और इन्द्रादिलिङ्गानां भूयस्त्वम् इति अनयोर्मध्ये परमेश्वरधर्माणाम् एव भूयस्त्वम् अस्मात् इन्द्रलिङ्गानां भूयस्त्वं सिद्धम् इन्द्रलिङ्गानां भूयस्त्वम् अहं त्वाष्टं त्रिशीर्षाणं त्वाष्टम् अहवनं तो त्रिशीर्षाणं त्वाष्टम् अहनम् इति इन्द्रस्य यत् लिङ्गं तस्य मुख्यत्वं तस्य भूयस्त्वं सिद्ध्यते तत्सत्त्वेपि तेषां परमेश्वरधर्माणाम् इव उपक्रमारभ्योपसंहारपर्यन्तम् अनुवर्तमानतया भूयस्त्वं सौत्रेण अस्मिन् इति पदेन सूचितम् असिद्धम् इति भावः
जडचेतात्मा, अच्छा ये एतावता जातम, स्पष्टम जातम, क्यों जी शिवम मुनि जी, भवतां पुरतः ग्रन्थः वर्तते न वा? ये ग्रन्थं पुरतः संस्थाप्य एव अस्य अर्थः सम्यक् लगति। भवतु नाम जडचेतात्मचेतनात्मका इति यद्यपि पूर्वं ता एव एताः दशैव भूतमात्रा अधिप्रज्ञं दशप्रज्ञामात्रा अधिभूतम् इति भूतमात्राभिः सह परस्परापेक्षत्वेन उक्त्वा दशप्रज्ञामात्रा दशेन्द्रियाणि, तथापि अत्र नेमि अर नाभिदृष्टान्तोपन्यासपूर्वकं भूतमात्रसाधारत्वेन भूतमात्र आधारत्वेन प्राणाधारत्वेन च उक्त्वा दश संख्या राहित्याय ज्ञानस्वरूपाश्चेत् चेतना एव प्रज्ञामात्र शब्देन ग्राह्या इति भावः। तो एतावता जडचेदात्मकत्वं जड प्रपञ्चस्य जडचेदात्मकत्वम् इति साधितम्। तच्च एष लोकाधिपतिरेष लोकपाल एष लोकेश इत्युक्तम् औपसंहारिकम् आनन्दादिकं च परमेश्वर धर्मजातं समुच्चीयते। तत्र विवादः किं भवति? परमेश्वर धर्मः वा इन्द्रादिधर्मः वा? इन्द्रादिकस्य जीव प्रख्यात जीवस्य धर्मः वा? तत्र बाहुल्यं परमेश्वर धर्मात् अहम् इन्द्रः त्वाष्टमहनम् इत्यादि अहम् इन्द्रः अरुन्मुखानि तीन सालाविकेभ्यः प्रायच्छन् तत् अस्मिन्नपि इन्द्रस्य जीवत्वम् एव तत्र प्रज्ञापितम्। प्रज्ञात जीवभावः इन्द्रः अत्र वर्तते, न तु परमेश्वरभावः। अत्र परमेश्वर अस्मिन् केचित् प्राज्ञोऽस्मि प्राणात्मा प्राणात्मकत्वे अस्मिन् वाक्ये तु इन्द्रस्य परमेश्वरधर्माणाम् एव बाहुल्यं भवति। परमेश्वरधर्माणां जीवधर्माणां वा तत्र न्यूनातिरेक अत्र मीमांस्यते। येष लोकाधिपतिरेष लोकपाल येष लोकेश इत्युक्तम् औपसंहारिकम् आनन्दादिकं च परमेश्वरधर्म जातं समुच्चीयते। मामेव विजानीहि इति वचननिर्वाहार्थत्वेन उत्तरसूत्रम् अवतारयति। कथम्? जीवत्वाद अनुपास्योपीति। जीवत्वाद अनुपास्य जीवस्य क्वापि मोक्षादि प्रापकत्वं न प्रसिद्धं श्रुत्यादिषु। जीवान्योन्यं तत्र किं भवति? अन्धेनैव नीयमाना यथा अल्पज्ञत्व किञ्चित् कर्तृत्व ज्ञातृत्व भोक्तृत्व संसारित्व सुखित्व दुःखित्व सामान्यात् जीवद्वयोः अन्योन्योपास्योपासकभावः न सिद्ध्यति। नाम व्याकरणं वाच्यात्मक नाम वैशिष्ट्य संपादनं तद उभयं परमेश्वर कर्तृकम् इति एतावद् एव यद्यपि नाम रूपे व्याकरवाणी इत्यतः प्रतीयते, न तु तन्नाम वैशिष्ट्यं रूप वैशिष्ट्यं च परमेश्वर धर्मिकम् अपि इत्यपि प्रतीयते। तथापि तद्भेदं तर्हि अव्याकृतमासीत् तन्नाम रूपाभ्यां व्याक्रियते इति समानार्थश्रुत्यन्तरे अपरापि श्रुतिः वर्तते। नामरूपे हन्तत इमे नामरूपे व्याकरवाणी इति अस्मिन् वाक्ये नामवैशिष्ट्यं रूपवैशिष्ट्यं च परमेश्वरधर्मकम् इति इत्यतः परमेश्वर कर्तृत्वं नामरूपयोः परमेश्वर कर्तृकत्वं अत्र न सिद्ध्यति, न तु तन्नाम वैशिष्ट्यं वैशिष्ट्यं च परमेश्वर धर्मिकम् इत्यपि अत्र न प्रतीयते। नाम वैशिष्ट्यं रूपवैशिष्ट्यं च परमेश्वर धर्मिकम् इत्यपि अत्र न प्रतीयते। तथापि तद्भेदं तर्हि अपरापि श्रुतिः वर्तते। समानार्थश्रुति श्रुत्यन्तरे तद्भेदं तर्हि अव्याकृतमासीत् तन्नाम रूपाभ्यां व्याक्रियते इति। तो नामरूप व्याकरणस्य व्याकृतशब्दपरिगृहीत प्रलयदशोपसंहृत अनभिव्यक्त नामरूप परमेश्वर पर्यन्ततया स्पष्टम् आम्नातत्वात् इहापि बाहुल्यं
बहुश्यामिति, एकोऽहं बहुश्याम, एकोऽहं बहुश्यां प्रजा ये य इति श्रुतिः प्रागवर्णितपारमेश्वर बहुभवनसङ्कल्पानुगुण्यात् अनेन जीवेन आत्मना प्रविश्य इति जीवरूप जीवकशरीरेण स्वात्मना सर्वशब्दवाच्यत्वात् परमेश्वरस्वलिङ्गतया च स्वात्मना तेजः प्रभृति अनुप्रवेशोक्ते तदीय नाम रूप व्याकरणस्य स्वात्मपर्यन्तत्वावगत अवगत्यर्थत्वात् च नाम रूप व्याकरण श्रुत्या परमेश्वरस्य सर्वशब्दवाच्यत्वं सिद्ध्यति इति भावः। अपरापि श्रुतिः एवं विधाश्रुतिः वर्तते, तस्मिन्नपि परमेश्वरस्य सर्वशब्दवाच्यत्वं सिद्ध्यति। आदिशब्देन ऐतदात्म्यमिदं सर्वम् इति उपरितनवाक्यं च आत्मनि तिष्ठन् इत्यादि श्रुत्यन्तरं च सर्वशब्दवाच्यत्व उपादकः सार्वात्म्य प्रतिपादकं गृह्यते शास्त्रदृष्ट्या हि। शब्देन ऐतदात्म्यमिदम्, अत्र विच्छेदः इति शब्दे नैतदात्म्यमिदम् इति अशुद्धं मुद्रितम्। आदिशब्देन किम् ऐतदात्म्यमिदं सर्वं तत्सत्यं स आत्मा, तत्सत्यं स आत्मा तत्त्वमसि श्वेतकेतौ इत्यस्मिन् वाक्ये य आत्मनि तिष्ठन् य आत्मानं वेद यः यम इत्यादिवत् तत्रन्तर्यामि ब्राह्मणे या श्रुतिः वर्तते तत्रापि शब्दवाच्यत्व उपपादक सार्वात्म्यप्रतिपादकं गृह्यते इति तावता इन्द्रस्य मामुपास्व इति उपास्यत्वम् इन्द्रस्य देवताविशेषस्य न वर्तते, किन्तु परमेश्वरस्य एव इन्द्रभावम् इन्द्रः यथा स्वात्मानं जानाति प्राज्ञोऽस्मि प्राणात्मा इत्यादिवत् तस्य परमेश्वरस्य उपास्यत्वम् एतावता साधितम्। अत्र शास्त्रदृष्ट्या तूपदेशः, शास्त्रमूलादृष्टिः शास्त्रदृष्टिः, नामरूपव्याकरणश्रुतिमूला सर्वशब्दवाच्यत्वावगतिः सार्वात्म्यप्रतिपादकश्रुति शास्त्र मूलयोगाभ्यास प्रभवा स्वात्मभूत ब्रह्मानुभूतिश्च। शास्त्रदृष्टिः किम्? एकः नामरूपव्याकरणश्रुतिमूला सर्वशब्दवाच्यत्वावगतिः, सर्वशब्देन किम् अभिप्रेतं सर्वनाम सार्वात्म्यप्रतिपादकं सर्वत्वात् सार्वात्म्यप्रतिपादकशास्त्रमूलयोगाभ्यासात् स्वात्मब्रह्मानुभूतिश्च। तत् सर्व इति पदेन अत्र ये एकः श्लोकः यदि मनसि स्थाप्यते एतत् सर्वम् अस्य पुनः स्मरणे सौकर्यं भविष्यति। यस्मिन् सर्वं यतः सर्वं यः सर्वं सर्वतश्च यः यश्च सर्वमयो नित्यं तस्मै सर्वात्मने नमः। भवि यस्मिन् सर्वं यतः सर्वं यः सर्वं सर्वतश्च यः यश्च सर्वमयो नित्यं तस्मै सर्वमयं नित्यं तस्मै सर्वात्मने नमः। तो अत्र सार्वात्म्य सर्वशब्दवाच्यत्वावगतिः, सर्वशब्दत्वं परमात्मनः सर्वशब्दत्वम् अधिगम्यते, सार्वात्म्यम् अधिगम्यते, यश्च सर्वमयं नित्यं यश्च सर्वमयो मयः नित्यं सार्वात्म्यं प्रतिपादकशास्त्रमूलयोगाभ्यास प्रभवा स्वात्मानुभूति ब्रह्मानुभूतिश्च अत्र शास्त्रदृष्टिर्भवति। ये शास्त्रदृष्ट्या एव सर्वं सिद्ध्यते। सर्वशब्दवाच्यत्वात् इत्येतत् सर्वात्मत्व इत्यादित्यस्य अपि उपलक्षणं स्वशरीरकतया। स्वशरीरेन्द्रः स्वप्रयुक्तस्य मामिति स्वशब्दस्य स्वात्मभूतपरमात्मपर्यन्तत्वं पश्यन् मामेव विजानीहि इति स्वशरीरकं परमेश्वरम् एव उपास्यम् इति उपदिदेश इत्यर्थः। एतावता अस्य अग्रे शास्त्रदृष्ट्या तूपदेशः वामदेववत्। तत्र शास्त्रदृष्टिः किं? तत् शास्त्रदृष्टिः सर्वभावः सर्वात्म्यम् और सार्वात्म्यं सर्वरूपत्वम् इत्यादि शास्त्रदृष्ट्या यदधिगम्यते तदैव शास्त्रदृष्टिः। तत् शास्त्रदृष्ट्या उपदेशः वामदेववत्। सूत्रार्थः सम्यक् अधिगम्यते? भविभट्टजी न अधिगम्यते। किंचित किंचित ये पौर्वापर्यम् अत्र अपेक्षते।
किंचित ये पठ्यते पौर्णमासी शशधर इव यः प्रस्फुरन्निस्तरङ्गं चिद्व्योमस्फारनाद रुचिविसरलसद्बिन्दुवक्त्रोर्मिमालम् आद्यस्पन्दस्वरूपी प्रथयति सकृतोङ्कारशुण्डक्रियादृक् दन्त्यास्यूयं हठाद्वः प्रदहतु दुरितं शमयतु दुरितं शक्तिजन्मा गणेशः। तत्र औपनिषदमतानुगतम् आगममतं विवृण्वन् मातरं स्तौति। सर्वापि सर्व आगमशास्त्रं भवति वरवस्यारस्यकारः भास्वरानन्दनाथः लिखति यत् यथा कर्मकाण्डस्य स्मृतयः कर्मकाण्डस्य परिशिष्टः भागः तथैव ब्रह्मकाण्डस्य परिशिष्टः भागः आगमशास्त्रं वर्तते। तो केचित्सु एवमपि प्रथा वर्तते यत् आगमशास्त्रस्य श्रुतिभागेन समन्वयः क्रियते। सर्वापि आगमप्रक्रिया उपनिषत्सु एव वर्तते। उपनिषदोक्त उपासना एव आगमशास्त्रे भगवता परमेश्वरेण सरलीकृत्य लोकानां तत्र अधिकार अर्थात् अर्थित्वाधिकार इत्यादि वैकल्यम् उपलभ्य बीयमाने अधिकारे सरलीकृतं। यतोहि तस्य उपलब्धि सौकर्याय उपाये किमपि शैथिल्यं स्यात् इति कृत्वा भगवतः परमेश्वरेण आगमशास्त्रे उपनिषत् प्रत्यया एव तावत् उपनिबद्धाः। साम्प्रतम् अनुगतम् आगममतं विवृण्वन् मातरं स्तौति। ग्रन्थिपञ्चकविभेदिनी चितिः ग्रन्थिपञ्चकविभेदिनी चितिः पञ्चतारलिपिवृत्तिसूचिता पञ्चतारलिपिवृत्तिसूचिता ये यमम्ब परधाम्नि ते तनुः ये यमम्ब परधाम्नि ते तनुः योनि पंचकमयी निराकृतिः। योनि पञ्चकमयी निराकृतिः। ये आकृति ही किं भवति? आकृति भवति ये किं वर्तते किं आस्यपाददशकां सेवे महाकालिकां, ये सम्पूर्णं स्मर्यते। प्रथम चरित्रस्य ध्यानम्। खड्गं चक्रगदेषु चापपरिगां चूलं वसुन्तीं शिरा करेश ददतीं करे स्त्रीणां सर्वाङ्गभूषावृतां नीलाश्मत्तुतिमास्य पाददशकां सेवे महाकालिकां या यो सौधभिरे स्वपिते हरौ कमलदौ हन्तुं मधुं कैटवम्। ये भवति आकृतिः। यामत् स्तौत स्वपिते हरौ कमलजौ हन्तुं मधुं कैटवम्, तद्भवति आकृतिः। आकृतिः निराकृतिः भवति योनि पंचकमयी निराकृतिः। तो भगवत्याः आद्यायाः बीजयन्त्रे एक त्रिकोणाभ्यन्तरे द्वितीयं, तस्याभ्यन्तरे तृतीयं, तस्याभ्यन्तरे पंचम त्रिकोण पंचकमयी योनिः भवति त्रिकोण इत्यस्य पर्यायः। त्रिकोण पंचकमयी भगवत्याः विग्रह सूक्ष्म कलेवरं सूक्ष्म शरीरम आकृत्यादि रहितं भगवत्याः पंचभूत ग्रंथि पंचक या पंचतारलिपि इत्यादिभिः सूचितं यद् भगवत्याः सूक्ष्म शरीरं वर्तते परधाम्नि ते तनु योनि पंचकमयी निराकृति। अस्य पाठः यः कृतम् अस्माभिः। तो साम्प्रतं कालीरूपाया तस्या संहारकर्तृत्वं नादरूपायाश्च तस्याः स्पर्शवर्णमय पंचवर्गजैः पदवाक्यादिविस्तरैः जगत् सर्गकर्तृत्वं च दर्शयन् मातरं स्तौति। जगत् अत्र संहारमुखेन आद्यायाः सर्वादौ तत्र अस्य प्रतिपाद्यायाः देव्याः संहारमुखेनैव तत्र निरूपणं क्रियते। संहारकर्तृत्वं नादरूपायाः तस्याः स्पर्शवर्णमय पंचवर्गजैः पंचवाक्यादिविस्तरैः जगत्सर्गकर्तृत्वं दर्शयन् मातरं स्तौति। आदौ संहारः तदनन्तरं सर्गः। तो अत्र सातत्यं वर्तते। सततं पंचकृत्य विधायिनी सातत्यं पंचकृत्यानां सातत्यं वर्तते। भूयस्स्यात् प्रतिमीलनम्। संहारानन्तरं पुनः सृष्टिरनन्तरं स्थितिः, तदनन्तरं संहार, तदनन्तरम् अनाख्य इत्यादौ अक्रमः, क्रमवर्ज्यत्वं, क्रमस्तु। तो एवं मातरं स्तौति
स्पर्शवर्णमय पंचवर्गजै स्पर्शवर्णमय पंचवर्गजैः विस्तरैर्जननि मुद्रिता त्वया विस्तरैर्जननि मुद्रिता त्वया व्यक्तिभेदरचना समन्ततो व्यक्तिभेदरचना समन्ततो व्यक्तिधाम सहिता जगन्मयी व्यक्तिधाम सहिता जगन्मयी। स्पर्शवर्णमय स्पर्शाः कादिमान्तावसानाः कादिमान्त्याः स्पर्शाः येषां पञ्चवर्गः का च ट त प इति का च ट त प पञ्चवर्गजैः विस्तरैः त्वया मुद्रिता या व्यक्तिभेदरचना वर्तते सा समन्तता व्यक्तिधाम सहिता या संहारदशायां व्यक्तिभेदरचना समन्ततः त्वया मुद्रिता। मुद्रणं की मुद्रा भवति यथा मुद्रा ये मोहर इति नामधेया यथा कश्चित् वक्तव्यं लिखित्वा राजभटाः तस्य उपरि मुद्रां निवेशयन्ति। वाक्ये साभिप्राय निवेशनं भवति मुद्रा। मुद्रिता त्वया त्वया विस्तरैः सम्पूर्णं यत्किमपि सृष्टिजातं संहारावसरे त्वया सम्पूर्णं मुद्रितम् अर्थात् तत्सर्वं साभिप्राय निवेशनं मुद्रितानां पंच स्पर्शवर्ण मय वर्गजा एव विस्तराः इति त्वया मुद्रिता। तत् अन्यथा व्याख्यातुं न शक्यः। व्यक्तिभेदरचना समन्ततः परस्पर भिद्यमान ये रचना स्पर्शादीनां यद्वा सृष्टि प्रकार विषये सृष्टि प्रक्रिया विषये संहार विषये तद् बहुविधाः विकल्पाः सन्ति। तान् व्यक्तिधाम सहिता व्यक्तिभेदरचना समन्ततः व्यक्तिधाम सहिता त्वया मुद्रिता। अत्र मुख्यं मुद्रिता। अस्य किं वर्तते व्याख्यायाः किं नामधेयः क्रम प्रकाशे हे जननी संहारावसरे त्वया समन्ततः सर्वतः मुद्रिता पिहिता स्वस्मिन् उपसंहृता। मुद्रणं मुद्रिता स्वस्मिन् उपसंहिता यद्वा मुद्रादिरूपेण यथा प्रपञ्चस्य विस्तारः भवति खेचरी प्रवृत्ति खेचरी इत्यादि मुद्राभिः तत्र मुद्रासु प्रपञ्चस्य ज्ञेये अर्थात चैत्ये न्यूनताः भवति तदनन्तरं मोदस्य मोदं राति इति मुद्रा तो ते सर्वे त्वया मुद्रिता संहारावसरे स्वस्मिन् उपसंहृता बीजरूपेण उपसंहृता। हे जगन्मयी जगद्रूपा या व्यक्तिभेद रचना परस्पर भिद्यमान व्यक्ति संबंधिनी रचना सा सर्गावसरे स्पर्श वर्णमय वर्गपङ्कजैः स्पर्श संज्ञक वर्णमयाः तद्रूपायि पंचवर्गाः तज्जन्यैः विस्तरैः पदवाक्यादिरूपैः त्वया मुद्रिता इति अत्र अस्य अनुवृत्तिः स्यात्। व्यक्तिधाम सहिता व्यक्तीनां यद्धाम प्रकाशाविर्भावपूर्वकः व्यक्तिः अभिव्यक्तिः धाम सहिताः यत्र यस्मिन् धामनि व्यक्तयः भवन्ति जातिर् भवति व्यक्तिः भवति तत्र व्यक्तीनां यद्धाम प्रकाश आविर्भावः तत्र सर्वं त्वया मुद्रिता। अयं भावः सृष्टानां सर्वेषां प्राणिनां प्रारब्धकर्मोपक्षये सति संहारकाले त्वया स्वस्मिन् तिरोधापितं जगत् सर्गावसरे सृज्यमान सर्वप्राणिकर्मणाम् उद्बोधनात् नादक्रमेण जायमाने पंचवर्गजैः पदवाक्यादिरूपैः विस्तरैः पुनरपि आविर्भाव्यते। स भूरिति व्याहरत् स भूमिमसृजत् इत्यादि श्रुतिः। एव आदौ यथा सूर्य चंद्रमसौ धाता यथा पूर्वम् अकल्पयत्। सूर्य चंद्रमसौ धाता यथा पूर्वम् अकल्पयत् तो यथा पूर्वं तर्ह्येव अकल्पयिष्यति यथा यदि पूर्वम् अस्य संहारः अभविष्यत् संहारे सतीव पुनः सृष्टिर्भवति। तो एवं वेदशब्देभ्य एव आदौ पृथक् संस्थाश्च निर्ममे इत्यादि स्मृतिश्च। अनेन जगत् आविर्भावतिरोभावावेव उत्पत्ति विनाशौ न तु असतु जन्म सतो वा विनाशः।
तो जगतः आविर्भाव तिरोभावौ एव उत्पत्ति विनाशौ जगतः आविर्भावः तिरोधावः भवति। अत्र शैविका तत्र मते यथा प्रसेवकात् अक्षोट इति निस्सार्य भवति। तो अक्षोटः पूर्वमपि आसीत् वस्तुभूतः तत्र मायिकमपि अक्षोटः नास्ति वस्तुभूतः अक्षोटः अक्रोट् इति पदवाच्यं देशभाषायां प्रसेवकात् निस्सार्य यथा प्रस्तूयते एवमेव प्रपञ्चस्य पुरात् तिरोहितस्य एव प्रपञ्चस्य पुनः आविर्भावः भवति। आविर्भावः नाम प्रकटीकरणम् आविष्कारः नाम पुरा वर्तमानस्य वस्तुः केनचित् हेतुना प्रच्छन्नस्य तस्य तस्य किम् आवरणहेतूनाम् उपाकरणम् एव तावत् भवति आविर्भावः और तस्य पुनः प्रच्छादनं भवति तिरोभावः। तो इत्येव उत्पत्ति विनाशो भवति न तु असतो जन्म सतो वा विनाशः। अत्र महत् शास्त्रार्थः वर्तते। नासतो विद्यते भावो न भावो विद्यते सतः उभयोरपि दृष्टो अन्तस्त्वनयोः तत्त्वदर्शिभिः। असतः जन्म न भवति। असत्कारणवादीभिः असतः असद्भावस्तु कथमपि न जायते। सतः सदुत्पत्तिः वरं स्यात् किन्तु सतः असदुत्पत्तिरपि न भवति। सतः असदुत्पत्तिः नाम तदुत्पत्तिरेव न भविष्यति। तो एवं असतो जन्म और सतो विनाशः आगमशास्त्रे न स्वीक्रियते स्वभाव विरोधात्। तत्र सतः असत् प्रतियोगित्वात् असतः सत् प्रतियोगित्वात् अन्योन्य हेतु हेतुमद्भावः युक्तिसंगतः नास्ति इति व्याख्यातुः ये मतम्। सर्गः सदैव शक्तिरूपे वर्तते तथैव सर्गे आविर्भावात्। तो सर्गः पुरा एकवारं किम् आसीत् गृहीतं त्वया तव गर्भे सर्वं त्वय्येव स्थितः वृन्दचक्रं त्वय्येव वृन्दचक्रं स्थितः सृष्टिरूपवृन्दिचक्रं त्वय्येव स्थितः न शक्ति बहिर्भूतं किमपि वर्तते अतएव सर्गः सदैव शक्तिस्वरूपे वर्तते तथैव सर्गे आविर्भावात्। प्रलये तु तस्मिन्नेव तिरो भवति सर्गे त्वय्येतत् सृज्यते देवी किं वर्तते भवति त्वय्येतत् सृज्यते देवी त्वय्येतत् सृज्यते जगत् त्वय्येतत् पाल्यते देवी त्वमत्स्यन्ते च सर्वदा। उत्पत्ति स्थिति लय इति शक्ति तत्त्वे भवति शिवे नहि। त्वय्येतत् सृज्यते त्वमत्स्यन्ते च सर्वदा। सर्गः प्रलये तु तस्मिन्नेव तिरो भवति एवं सति सर्गो वस्तुतो अक्रम एव। सर्गः अक्रमः तर्हि एव भवति यतो एतः सर्गे संहारः न भवति। सर्गे तत्र वस्तुतो अक्रम एव। अक्रमः नाम संहारात् अनन्तरं यत् तस्मिन् बीजरूपेण अवस्थितं यत् विश्वं तस्मिन् क्रमः उत्पत्ति स्थितिलय इत्यादि क्रमः न भवति अक्रमः भवति। तथापि तस्य सक्रमत्वेन स्फुरणं च तदाविर्भाव हेतुः। अक्रमः सर्गः सृष्ट्यादिक्रमेण तस्य क्रमत्वेन एव स्फुरणं भवति। वस्तुतस्तु स्वरूपतः सर्गः अक्रम एव। सक्रमात् योनिपञ्चकात् एव। योनिपञ्चकं भूतपञ्चकम् एव। यत्र योनिपञ्चकम् इत्यस्य पृथ्वी तेज वायु आकाश इत्यत्र अन्योन्य अत्र तस्मिन् प्रविष्टस्य भगवत्याः एव तत् एते पृथिव्यात् आपः पृथिव्यां किं वर्तते आकाशः जायते आकाशात् वायु यत्र सप्तम्याः अन्योन्य यत् जन्यजनकत्वभावः तत्र एतेषाम् आकाशादीनां न भवति किन्तु अंतर्यामिनी रूपेण प्रविष्टायाः शक्तिरेव भवति। योनिपञ्चकं भूतपञ्चकम् एव तस्य सक्रमत्वे मानं तु एतद्वा एतस्मादात्मान आकाशात् मानं प्रमाणं श्रुति प्रमाणम् आकाशाद् वायुरापः अद्भ्यः पृथ्वी इत्यादयः श्रुतयः एव इति आगमसिद्धान्तम् उपदिदिक्षुः। तत्र वस्तुतस्तु वैदिकं किन्तु तथापि यत्रापि ये पञ्चभूतात्मकत्वं यत्र भवति प्रपञ्चस्य निरूपणं तत्र आगमसिद्धान्ते एव तावत् जनैः स्वीक्रियते।
आदितक्रममयी भिरम्बयः आदितः क्रममयी फिरम्पयः पञ्चभिर्भवति योनिविश्वतः पञ्चभिर्भवति योनिभिः स्वतः अक्रमः क्रममयस्त्वदाश्रयात् अक्रमः क्रममयस्त्वदाश्रयात् अक्रमः स्फुरति सृष्टिलक्षणः अक्रमः स्फुरति सृष्टिलक्षणः तत्र आदितः क्रममयी विरम्बयः आदितः सृष्टिकाले यः क्रममयी हेयम्ब यः पञ्चभिर्नवयोनिभिः स्वतः यः अक्रमः भवति तो आदितः शिक्षि तत्र सर्गसमये या क्रममयी क्रममयः त्वदाश्रयात् अक्रमः अपि त्वदाश्रयात् क्रममयः सक्रमः स्फुरति सृष्टिलक्षणक्रमः सक्रमः स्फुरति यद्यपि सर्गः अक्रमः भवति तथापि त्वदाश्रयात् सक्रमः स्फुरति यदा कस्मिन् कक्षायां ये बालकाः कूर्दन्ति फुर्दन्ति अन्योन्यं न ये तत्र बालकाः तत्र महत् कोलाहलं कुर्वन्ति यदानीम् अध्यापिका तत्र प्रापयति तत् सर्वेपि यथास्थानम् उपतिष्ठन्ति यः यस्यां पङ्क्तौ उपाविष्ट तस्मिन् स्वस्वपङ्क्तौ उपविशति तत्र सर्वं व्यवस्थितं जायते एवम् अक्रमः तत्र प्रपञ्चोत्तीर्ण तत्र सर्ग अनाख्यदशायां सृष्टिस्थितिलय तिरोधान इत्यादि क्रमः तत्र न भवति सर्गः किन्तु तत्र बीजरूपेण अवतिष्ठति तो एवं तत्र अक्रमः सृष्टिकाले त्वदाश्रयात् अक्रमः अपि सक्रमतया स्फुरति तो तत्र अक्र सक्रमस्य स्फुरणं किं सृष्टिलक्षणः यः क्रमः क्रममयः त्वदाश्रयात् सक्रमः स्फुरति अन्यथा तु अक्रमः सर्गादिकाले स्वभावतः निसर्गतस्तु सर्गः भवति अक्रमः अस्य ये श्वः विचारयिष्यामः कर्मप्रकाशिका श्वः विचारयिष्यामः ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानंदरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घनस्वात्म परमात्मा